भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेधुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीघ्राय च नमः भून्याय च वस्त्रन्याय च नमः स्रोतस्याय च द्वीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो उर्मध्याय च क्षेम स्थैर्य धैर्य विजय वीर्य अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मनोवांच फलसिद्ध्यर्थं मम दैवक अधिदैवक अधिभौतिक समस्त नवग्रह दोष शांत्यर्थं नवग्रह देवता ओम कर्म करिष्यामः नवग्रह देवताभ्यो नमः। ओम नमो भगवते वासुदेवाय नमः।